शिवमहिम्ना स्तोत्रम् महिम्ना पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरा अथा वाचा सर्वा स्वमतिपरिणामावधि गृह्णन् ममापि सा स्तोत्रे हरनिरपवादा परिकरा अतीतापन्थानं तव च महिमा वाङ्मनसयोरताद्यावृत्यायं चकितमतिधत्ते श्रुतिरपि सकस्य स्तोतव्या कतिविधगुणा कस्य विषयापदि त्वर्वाचीने पतति न मना कस्य न वचा मधुस्फीता वाचा परममृतं निर्मितवतास्तवन् ब्रह्मन् किं वागपिशुरगुरोर्विस्मयपदम् ममा त्वयितां वाणीं गुणकथनपुण्येन भवता पुनामीत्यार्थेऽस्मिन् पुरमथ न बुद्धिर्व्यवसिता तवीश्वर्यं यत्ता जगदुदयरक्षा प्रलयकृत्रयी वस्तुभ्यस्तं त्रिषु गुणभिन्नासु तनसु अभाभ्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याघ्रोऽसिं विदधतैहैके जडधिया किमिहा किङ्काया स खलु किमुपायास्त्रिभुवनं किमाधारो धातास्त्रिजति किमुपादान इति च अतक्रेश्वर्ये त्वेयनवसरदोस्थो हतधिया कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगता अजन्मानो लोका किमवयववन्तोऽपि जगतामधिष्ठातारं किं भवविधिरनादृत्य भवति अनीसो वा कुर्याद्भुवनजननेकः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंसेरत इमे त्रयी सांख्यं योगा पशुपतिमतवैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदापथ्यमिति च रुचीनां वैचित्र्याद्रिजकुटिलनानापथजुषां नृणामीको गम्यास्त्वमसि पयसा मार्णवैव महोक्षखड्वाङ्गं परसुरजिनं भस्मफणिना कपालं चेति यत्तव वरदतन्त्रो प्रकरणं सुरास्तां तां वृद्धिं ददति च भवाद्भूप्रीणहितां न हि स्वात्मा रामं वृषयमृगतृष्णा भ्रमयति ध्रुवं कशे सर्वं सकलमपरस्वाध्रुवमिदं परोधोर्व्याधोर्वे जगति गदतिव्यस्तविषये समस्तेऽपि तस्मिन् पुरमथनतैर्विस्मितैवासुवं जेहेमि त्वां न खलु ननु दृष्टा मुखरता तवीश्वर्यं यत्नाद् यदुपरि विरञ्चो हरिरदा परिच्छेतुं याता वनलमनलस्कन्धवपुषा ततो भक्तिश्रद्धा भरगुरुगृणाभ्यां गिरिशया स्वयं तस्थिताभ्यां तव किमनुवृत्तिर्न फलति अयत्नाद्यापद्य त्रिभुवनमवेराभ्यतिकरं दशास्यो यद्बाहुन्न वृकरणकण्डो परवसान् शिरापद्मासीणीरतितचरणाम्बोरुहबले शिरायास्त्वा भक्तिस्त्रिपुरहरविस्फूर्जितमिदम् अमुष्या त्वसेवा समधिगतशारम्बुजवनं बलात् कैलासेऽपि त्वदधिवसतो विक्रमयता अलभ्यपातालेऽप्यलसचितलाङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीद्ध्रुवमुपचितो मुह्यति खला यदिन्द्रिं स्तोत्राम्नो वरद परुमोच्चैरपि सति मदश्चक्रे बाणा परिजनविधेयास्त्रिभुवना
न तच्चित्रं तस्मिन् वरिवसितरित्वा चरणयोर्न कस्याप्युन्नन्ते भवति शिरसा स्वै यवनति अखण्डा ब्रह्माण्डक्षयचकितदेवासुरकृपा विधिया स्यासीद्यास्त्रिनयनविषं संहृतवता शकल्मासा कण्ठे तव न कुरुते नास्त्रियमहो विकारोऽपि शल्यो भुवनभयभङ्गाभ्यसनिना असिद्धार्थानेव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखा सपश्यानि सा त्वामितरसुरसाधारणमभूस्मरस्मर्ताभ्यात्मा न हि वपि सुपथ्या परिभवा महीपादाघाता व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्याद्भुजपरिग्रहोग्राग्रहगणं मुहुर्द्योर्दोस्त्यं याज्ञनिबितजटाटाडिततटा जगद्रक्षायै त्वं नटसि ननु वामेव विभूता वियद्यापीतारा गणगुणितवेन्द्रोद्गमरुचि प्रबाहो वाराम्या पृषतलगुदिष्टा शिरसिते जगद्वीपाकारं जलधिवलयन्तेन कृतमे त्वनेनैवोन्नेयं धृतमहिमदिव्यं तव वपु रथाच्छोणीयन्ता सतधृतरगीन्द्रो धनुरथो रथाङ्ग्रे चन्द्रार्को रथचरणपाणिशर इति दिदाक्षोस्ते कोऽयं त्रिपुरतृणमाण्डवरविधिर्विधेये क्रीड्यन्त्यो न खलु परतन्त्रा प्रबुधिया हरिस्ते साहस्रं कमलबलिमादाय पदयोर्यदेको नेतस्मिन्निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकापरिणिसिमशोचक्रवपुषा त्रयाणां रक्षायै स्त्रिपुरहरजाग्रार्ति जगताम् कृतो सुप्ते जाग्रस्त्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्थं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्षा क्रतुषु फलदाना प्रतिभुवं श्रुतो श्रद्धां बद्ध्वा दृढपरिकरा कर्मसु जना क्रिया दक्षो दक्षा क्रतुपतिरधीशास्तनुभृता मिषीणां मार्वीज्यं शरणदशदस्यासुरगणा क्रतुभिस्त्वत्तः क्रतुफलविधानां व्यसनिनो ध्रुवं कर्तो श्रद्धा विदुरमभिचाराय हिमखा प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहिद्भूताम्रिरमैषविष्यास्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतमुमुं त्रसन्त्यं तेद्यापि त्यजति न मृगाभ्याधरभषा स्वलावण्या संसाधृतधनुषमह्नाय तृणव पुरा पुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रीणं देवी यमनिरतदेहार्धघटना दवैति त्वां मद्दा वदवरदमुग्धा युवतया शमशानेष्वा क्रीडा स्मरहरपिशाचा सहचराश्चिता भस्मालेपा श्रीगपिनिकरोटी परिकरा अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मात्रीणां वरद परमं मङ्गलमसि मना प्रत्यक्षिते सविधमवधायात्तमरुता प्रहिष्याद्रुमाणा प्रमदसलिलोत्सङ्गृतदृशा यदा लोक्याह्लादं हृदैव निमज्जामृतमये ददत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान्
त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योमा त्वमुधरिणीरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतगिरं न विद्मस्तत्तत्त्वं वहिमिह तु यत्त्वं न भवसि त्रयीतिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि शुरा नकारा देवर्णिस्तिभिरविदधातीर्णवकृति तुरीयं ते धामा ध्वनिभिरवरुन्धा न मणुभिः समस्तं व्यस्तं त्वं शरणदगृणात्योमिति पदम् भवा सर्वो रौद्रा पशुपतिरथोग्रासहमहांस्तथा भीमीशानाभिति यदभिधानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरितदेवाश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो निदिष्ठाय प्रियदवदविष्ठाय च नमो नमः चोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय स्त्रीनयनयविष्ठाय च नमो नमः सर्वास्मै ते तदितमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तो भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुकृते सत्तोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रे गुण्ये शिवाय नमो नमः कृशपरिणितचेता क्लेशक्वस्यं क्वचेदं क्वच तव गुणसीमोल्लङ्घनीष्वददिद्धिः इति चकितममिन्द्रे कृत्य मां भक्तिराधा वरदचरणयोस्ते वाक्यपुष्पोपहारम् अशतगिरिशमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरुशाखा लेखनीपत्रमुर्भिः लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्द्रमौलेर्गतितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठा पुष्पदन्ता विधानो रुचिरमलगुवृत्तैस्तोत्रमेतच्चकार अहरहर वनद्यं दूर्जटे स्तोत्रमेत पठति परमभक्त्या शुद्धचित्तापमान्यः स भवति शिवलोके रुद्रतुल्यास्ततात्र प्रचुरतरधनायो पुत्रवान् कीर्तिमाश्च महिषानापरो देवो महिम्नो नापरास्तुतिः अघोरा नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नास्त्वपाठस्य कलां नारन्ति षोडशीं कुसुमदशननामा स्वर्गगन्धर्वराजः शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एव शरोषास्तवनमिदमकार्षे दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्या प्राञ्जनिन्नान्यचेताः व्रजति शिवसमीपं किन्नरेस्तूयमानः स्तवनमिदममोघं पुष्पदन्ता प्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनूप्यं मनोहारी शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयो अर्पिता तेन देवेशा प्रीयतां मे सदाशिवा तव तत्त्वं न जानामि कीदृशोऽसि महेश्वरा यादृशोऽसि महादेवा तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्ता शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल विषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः गन्धर्वराज पुष्पदन्तकृत शिवमहिम्ना स्तोत्रं सम्पूर्णम्।